వరంగల్లో ఇండస్ ఫౌండేషన్ ఆధ్వర్యంలో మహాశివరాత్రి వేడుకలు ఘనంగా జరుగుతున్నాయి. ఇప్పుడు అలా చూద్దాం. భోళా శంకర భగవానికి, భక్తవత్సల భగవానికి ఈ అవకాశాన్ని కల్పించిన మా ప్రియతమ రాకేష్ రెడ్డి గారికి హృదయపూర్వక ధన్యవాదాలు తెలుపుకుంటూ మా ఈ కార్యక్రమాన్ని ముగిస్తున్నాం. ధన్యవాదాలు. हरा पार्वतीनाथ गंगाधरा, हरा पार्वतीनाथ गंगाधरा, उमानाथ शैलेश शंभो हरा, हरा पार्वतीनाथ गंगाधरा, फणिभूषा हर प्रभु परमेश, प्रसन्न वदन विभु विश्वेश, इंदुकलाधर ईश्वर पुरहर, इंदुकलाधर ईश्वर पुरहर, अनयमु ममुगनि करुणतु ब्रूवर, हरा पार्वती नाथ गंगाधरा, सकल मुनीवे साधु जनाश्रय, सततमु निन्ने भजियुंदुनया, सांब सदा शिव भोला शंकर, संगीतार्चन सेतुर शंकर, हरा पार्वती नाथ गंगाधरा, वेंडिकोंडपै वेलसिन देवर, नाट्यमु सलिपे नटन मनोहर, नमक चमकमुल अभिषेकिंतुर, नीराजन सेवलंदुको शशिधर, हरा पार्वती नाथ गंगाधरा, उमानाथ शैलेश शंभो हरा, हरा पार्वती नाथ गंगाधरा, हर गंगाधरा शिव शंभो हरा, हर गंगाधरा. ధన్యవాదాలు. ఓం నమః శివాయ. వెనకాల ఉన్న వాళ్ళు కుర్చీలు లోపలికి వచ్చే వారికి దారి ఉంచాలి. అందరూ కూర్చోవాలి. శరణ్యే త్ర్యంబకే దేవి నారాయణి నమోస్తుతే. దివ్య కర్పూర మంగళ నీరాజనానంతరం శుద్ధ ఆచమనీయం సమర్పయామి. నమస్కరోమి. నమః పార్వతీపతయే. హర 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 మహాదేవ హర. భోలా శంకర భగవానికి. అందరూ అనండి. నమస్కారం పెట్టండి అందరూ. హర హర మహాదేవ్ మహాదేవ. అందరూ అనాలి మహాదేవ. హర హర మహాదేవ శంభో శంకర. ఓం నమః శివాయ. అందరూ ఒకసారి గట్టిగా ఓం నమః శివాయ, ఓం నమః శివాయ, ఓం నమః శివాయ. योपां पुष्पं वेद पुष्पवान् दयावान्
पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति अग्निरायतनं वेद आयतनवान् भवति आपो वै अग्निरायतनम् आयतनवान् भवति वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति वायोरायतनं आयतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै नपायतनम् आयतनवान् भवति यो मुष्यतपद आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपद आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणाम् आयतनं वेद आयतनवान् भवति आपो वै नक्षत्राणाम् आयतनं वेद भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो यो वा अपामायतनम् आयतनवान् भवति पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनो आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा आयतनम् अपामायतनम् आयतनवान् भवति संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनो आयतनवान् भवति एवं वेद योपामायतनं यो वेद सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति तद्विष्णोर्बलमाहुः का दीप्तिः किं परायणम् एको यद्धारयद्देवः रेजति रोदसी बुभे वाताद्विष्णोर्बलमाहुः अक्षराब्दीप्तिरुच्यते त्रिपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम् आतनुष्व प्रतनुष्व उद्धमाधवसन्धमा आदित्ये चन्द्रवर्णानां गर्भमाधेहि यः पुमान् इतः सिक्तकुं सूर्यगतं चन्द्रमसे वसङ्कृधे नारादं जनयाग्रेज्ञं य एको रुद्र उच्यते ॐ पुरुषस्य विद्वसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् अधैतं विष्णवे चरुन्निर्वपति यज्ञो वै विष्णुः एवं तदप्रतिष्ठते स्तोत्रजहोति विष्णवे स्वाहा यज्ञाय स्वाहा विष्णायै स्वाहेति पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् पुरुषाय विद्महे वक्रतुण्डाय धीमहि